च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च वियुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च ज्येष्ठाय च नमो विभीष्टमाय च श्रुते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथवाय च नमः आसवे च अजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च पुष्पन्याय च नमः स्रोतश्चाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्धनुजाय च नमः स्वभ्याय च प्रदसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रदश्रवाय च नमः आशुपात्रं मधुः पूर्णं दधाति मधव्यो सानिति एकदा ब्रह्मणोपहरति एकदैव यजमानायुस्तेजो दधाति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं परमेष्ठ्यकं राज्यं महाराज्यमाधिपत्यं सम्राज्यं च विराज्यं चाभिश्रीर्याजना गृहे लक्ष्मीराष्ट्रस्यां खेतया मासकुं सृजामसि अघोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्तोत्ररूपेभ्यः कर्पूरमङ्गलनीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि हर नमः पार्वतीपतये हर हर महादेव श्रीमद्रमारमण गोविंद हरि।